आरम्भे अस्माकं श्लोकं वदामः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। अत्र वयं पुस्तकं स्वीकुर्मः। पुस्तके द्वितीयपाठे अभ्यासः। द्वितीयपाठ अभ्यासे अन्तिमघट्टे स्मः। अत्र पुटसंख्या 20, तमिळ् पुस्तके पुटसंख्या 20, प्रवेशपाठः द्वितीयपाठः, अनन्तरम् अत्र चतुर्थ अभ्यासः। अत्र किम् अस्ति? उदाहरणं त्वं गच्छसि अहं गच्छामि। अतः मध्यमपुरुषे दत्तमस्ति चेत् उत्तमपुरुषे परिवर्तनं करणीयम्। उत्तमपुरुषे दत्तं चेत् मध्यमपुरुषे परिवर्तनम्। अतः उत्तमपुरुष मध्यमपुरुष द्वयोः मध्ये एव परिवर्तनम्। अस्तु, त्वं नयसि अहं नयामि। कारणं किं? त्वं एकवचने अस्ति, अतः उत्तमपुरुषे एकवचनम् अहम्। अतः नयसि नयामि भवति। अहं नयामि। अहं धावामि अस्ति किल? अस्तु, अहं धावामि, त्वं धावसि। अहं तु एकवचनमेव, अतः अहं धावामि, त्वं धावसि। यूयं खादथ, अत्र बहुवचने अस्ति मध्यमपुरुषे, अतः उत्तमपुरुषे बहुवचनम् आवश्यकम्। यूयं स्थाने वयं भवति। वयं खादामः। अनन्तरं वयं स्मरामः। अतः अत्र यूयं स्मरथ, द्वितीयथ यूयं स्मरथ। त्वं तिष्ठसि अहं तिष्ठामि। अत्र त्वं तस्यापि परिवर्तनं भवति, अनन्तरं क्रियापदस्यापि परिवर्तनं भवति। कारणं किं? सर्वदा क्रियापदं कर्तारम् अनुसरति। यदा कर्तृपदे किमपि परिवर्तनं भवति चेत् क्रियापदस्य परिवर्तनमपि निश्चयेन परिवर्तनं करणीयमेव। अतः यदा त्वं स्थाने अहं भवति, पुनः अत्र तिष्ठसि स्थाने तिष्ठामि भवति एव। वयं पठामः, यूयं पठथ। अस्तु, इदानीं द्वितीयपाठः समाप्तः। तृतीयपाठे वयं प्रवेशं कुर्मः। भाषाभ्यासः भाषते सर्वं आत्मनेपदीनां लट्। दरिद्रः कष्टं सहते। अत्र आत्मनेपदी लट् कीदृशरूपं स्वीकरोति? वन्दते, वन्देते, वन्दन्ते, वन्दसे, वन्देते, वन्दद्वे, वन्दे, वन्दावहे, वन्दामहे। वयं किं कुर्मः? अत्र आत्मनेपदीनाम् एक टेम्प्लेट् वन्द् धातु भवतु, अनन्तरं परस्मैपदीनाम् एक टेम्प्लेट् पट् भवतु। अतः वर्तमानकाल लट् भवतु, लोट् भवतु, लङ् भवतु, लिट् भवतु, पट् धातूनां रूपाणि वयं स्मरामः। तद् टेम्प्लेट् भवतु। तादृशमेव अन्य धातूनां रूपाणि वयं वक्तुं समर्थाः भवामः। तादृशमेव अत्र आत्मनेपदी मध्ये वन्द् धातु एक टेम्प्लेट् भवतु। अतः वन्द् धातोः लट् रूपाणि, लङ् रूपाणि, लोट् रूपाणि, लृट् रूपाणि वयं जानीमः चेत्
अन्यधातूनां समानरीत्या वयं रूपाणि ज्ञातुं शक्नुमः। सर्वाणि पदानि धातूनां रूपाणि ईदृशम् इति न, दशगणाः सन्ति, अधिकतया ईदृशं भवति। अग्रे वयं गच्छामः वा? तादृशम् अत्र अस्ति। अत्र सर्वं वयं दृष्टवन्तः। अनन्तरं किमपि समस्या अस्ति चेत् रेकार्ड् पश्यन्तु, रेकार्ड् पश्यन्तु। पुनः अत्र गमनं न आवश्यकं, केवलम् अभ्यासं कुर्मः। पुटसङ्ख्या 9, तृतीयपाठे पुटसङ्ख्या 9 तत्र दत्तमस्ति। इक्षते, इक्षेते, इक्षन्ते आत्मनेपदीनां वर्तमानकाल लट् रूपाणि एव। अत्र एकवचनं, द्विवचनं, बहुवचनम् इति वचनत्रयं भवति। अत्र एकवचनं वा बहुवचनं वा द्विवचनं वा दत्तमस्ति, अन्यद्वयं पूरयतु इत्येव अभ्यासस्य लक्ष्यं। वन्दते दत्तमस्ति, अतः वन्दते, वन्देते, वन्दन्ते। यतते, यतते, यतेते, यतन्ते। अनन्तरं शङ्कन्ते इति दत्तमस्ति। शङ्कते, शङ्केते, शङ्कन्ते। अनन्तरं शोभेते इति दत्तमस्ति, द्विवचनं मध्यमपुरुषे। अतः शोभसे, शोभेते, शोभद्वे। अनन्तरं याचसे, याचसे, याचेथे, याचद्वे। सहसे, सहसे इत्युक्ते मध्यमपुरुषे एकवचनं। त्वं सहसे, सहेते, सहद्वे। त्वं सहसे, युवां सहेते, यूयं सहद्वे। अन्य किमपि भवितुं न अर्हति। अत्र सहेते भवति चेत् तत्र युवाम् इति एकपदमेव भवितुम् अर्हति। सहद्वे भवति चेत् यूयम् इति एकपदमेव भवितुम् अर्हति। अन्य किमपि पदं तत्र भवितुं न अर्हति। तादृशमेव सहसे इत्युक्ते त्वम् इति एकपदमेव भवितुम् अर्हति। त्वं सहसे, युवां सहेथे, यूयं सहद्वे। अनन्तरं त्रायसे, त्रायसे, त्रायेथे, त्रायद्वे। त्रायेथे दत्तमस्ति, अतः वयं पूरयामः। त्रायसे, त्रायद्वे इति रूपद्वयं वयं पूरयामः। अनन्तरं भाषामहे दत्तमस्ति, अतः उत्तमपुरुषे अस्ति। भाषे, भाषावहे, भाषामहे। अनन्तरं श्लाघे, पुनः उत्तमपुरुषे एकवचनम्। अहं श्लाघे। अनन्तरं श्लाघावहे, श्लाघामहे। अहं श्लाघे, आवां श्लाघावहे, वयं श्लाघामहे। अन्यत् अत्र किमपि अन्यपदं भवितुं न अर्हति। अहं श्लाघे तदेव भवति। अहं श्लाघे। अनन्तरम् आवां श्लाघावहे, वयं श्लाघामहे। अनन्तरम् ऊहे, पुनः उत्तमपुरुषे अस्ति, एकवचने अस्ति। अहम् ऊहे, ऊहे, ऊहावहे, ऊहामहे। अनन्तरं सेवावहे दत्तमस्ति। सेवावहे द्विवचनम् उत्तमपुरुषे, अतः अहं सेवे, सेवे, सेवावहे, सेवामहे। अनन्तरं लज्जद्वे इति दत्तमस्ति। लज्जद्वे मध्यमपुरुष बहुवचनं। यूयं लज्जद्वे। अनन्तरं त्वं लज्जसे, युवां लज्जेते। लज्जसे, लज्जेते, लज्जद्वे इति रूपाणि भवन्ति। अनन्तरम् अग्रिम दशमपुटे अत्र बहुवचनरूपं परिवर्तनम्। अत्र एकवचनं दत्तमस्ति, एकवचनवाक्यं। बहुवचने परिवर्तनं कुर्वन्तु इति। योधः युध्यते, योधाः युध्यन्ते। देवः त्रायते, देवाः त्रायन्ते।
त्रायते इत्युक्ते रक्षणं करोति इति अर्थे त्रायते त्रायन्ते सस्यं वर्धते सस्यानि वर्धन्ते कारणं सस्यं नपुंसकलिङ्गम् अतः सस्यानि सस्यं वर्धते सस्यानि वर्धन्ते त्वं लज्जसे यूयं लज्जत्वे कारण त्वं मध्यमपुरुषे एकवचने अस्ति अतः मध्यमपुरुषे बहुवचनरूपं यूयम् अतः यूयं लज्जत्वे त्वं यतसे यूयं यतद्वे त्वं याचसे यूयं याचद्वे अहम् ऊहे वयम् ऊहामहे अनन्तरम् अहम् ईक्षे ईक्षे इत्युक्ते पश्यति ईक्षणम् अहम् ईक्षे अहं पश्यामि तदेव अहम् ईक्षे इत्युक्ते अहं पश्यामि अहम् ईक्षे वयम् ईक्षामहे वयं पश्यामः भवति परस्मैपदी भवति चेत् अत्र वयम् ईक्षामहे भवति अहं शङ्के वयं शङ्कामहे त्वं वन्दसे यूयं वन्दद्वे त्वं वन्दसे यूयं वन्दद्वे अनन्तरम् अग्रिम अभ्यासः अत्र वन्द् बाष् श्लाघ् इति अत्र धातूनाम् एक आवलिः अस्ति अनन्तरम् अत्र अभ्यासः अपि अस्ति त्वम् इदानीं यत् वन्द् मध्ये अस्ति चेत् वन्द् धातूनां रूपाणि अत्र भवन्ति त्वं वन्दसे अहं वन्दे वयं वन्दामहे सः वन्दते तादृशं पूरणीयं तत्र अनन्तरं बाष् धातु अस्ति इति कारणात् हरिः भाषते हरिः प्रथमपुरुषे एकवचनम् अतः भाषते ते भाषन्ते प्रथमपुरुष बहुवचनं भाषन्ते यूयं भाषद्वे मध्यमपुरुष बहुवचनम् अतः भाषद्वे अहं भाषे उत्तमपुरुषे एकवचनम् अहं भाषे अनन्तरं श्लाघ् तमिळ् भाषायां श्लाघयति इति वदति तदेव श्लाघनं श्लाघ् वयं श्लाघामहे यूयं श्लाघद्वे जनाः श्लाघन्ते अहं श्लाघे अस्तु इदानीं 11 पुटः अत्र उदाहरणमस्ति नमति वन्द् वन्दते अत्र समानार्थ परस्मैपदी धातुः दत्तमस्ति क्रियापदं दत्तमस्ति तस्य तुल्य एक आत्मनेपदी रूपमपि धातूनां प्रयोगः अस्ति अतः इदानीम् आत्मनेपदी रूपं वयं लिखामः इदानीं वदति वदति भाषते समानमेव अतः वदति स्थाने भाषते लेखनीयं केन कारणेन वदति एकवचने अस्ति वदति प्रथमपुरुषे अस्ति अतः भाषु धातु भाषते भवति तद् समानं तादृशमेव अतः लेखनीयम् अनन्तरं वदसि इदानीं वदसि किं भवति मध्यमपुरुषे एकवचनम् अतः अत्रापि भाषु धातु किं करणीयं मध्यमपुरुषे एकवचनं तद् भाषसे वदामः भाषामहे वदामः उत्तमपुरुष बहुवचनम् अतः भाष् धातोः उत्तमपुरुष बहुवचन रूपं भाषामहे स्पष्टम् अनन्तरं पश्यति ईक्ष ईक्ष पश्य समानार्थे भवति पश्यति परस्मैपदी ईक्षते आत्मनेपदी रूपं पश्यति पुनः प्रथमपुरुषे एकवचने अस्ति अतः ईक्षते अनन्तरं पश्यामः ईक्षामहे पश्यन्ति अत्र एक मुद्रणदोषः अस्ति तत्रापि ईक्ष् इति लिखन्तु वन्द् इति अस्ति मम पुस्तके अतः तत्रापि ईक्ष् एव पश्य वदति ईक्ष् एव अतः पश्यन्ति ईक्षन्ते ईक्षते ईक्षेते ईक्षन्ते
नमामः तत्र वन्द् नमति वन्दते समानार्थकः नमामः उत्तमपुरुष बहुवचनम् अतः वन्द् धातोः उत्तमपुरुष बहुवचन रूपं वन्दामहे अतः वन्दामहे लिखामः नमसि मध्यमपुरुष एकवचनम् अतः वन्दसे नमसि वन्दसे तुष्यति मोदते तुष्यति प्रथमपुरुष एकवचनम् अतः मोदते प्रथमपुरुष एकवचनं तुष् इति सन्तोषः तुष् धातुतः एव सन्तोषः इति पदम् अतः तुष् मोदते तदपि सन्तोषविषयः मोदते अस्तु अग्रे गच्छामः अग्रे पुनः कथा अस्ति कथायाः अन्ते प्रश्नाः सन्ति कथाम् अहं पुनः न पठामि एक जम्बूकः अनन्तरं द्राक्षाफलकथा वयं जानीमः एव पूर्वं पठितवन्तः एव इदानीं समयः गच्छति इति कारणात् अहं न पठामि अत्र प्रश्नः अस्ति जम्बूकः आहारार्थं कुत्र अटति वने अटति जम्बूकः आहारार्थं वने अटति अनन्तरम् अन्य प्रश्नः जम्बूकः किं पश्यति जम्बूकः द्राक्षालतां पश्यति द्राक्षालतां जम्बूकः पश्यति लतायां कानि सन्ति लतायां फलानि सन्ति लतायाम् अनेकानि फलानि सन्ति लतायां बहुफलानि सन्ति किमपि लिखतु अनन्तरं द्राक्षाफलानि सन्ति लेखनीयं लतायां कानि सन्ति लतायां द्राक्षाफलानि केवलं फलानि इति न लिखतु द्राक्षाफलानि कथा मध्ये द्राक्षाफलानामेव प्रामुख्यमस्ति अनन्तरं जम्बूकः किं चिन्तयति अद्य मम द्राक्षाफलभोजनम् इति चिन्तयति आरम्भे तदेव चिन्तयति किल अद्य मम भोजनं द्राक्षाफलं भवतु अथवा द्राक्षाफलानि भवतु इति चिन्तयति जम्बूकः किं वदति इदानीम् अन्ते बहुवारं कूर्दनं करोति किन्तु न प्राप्नोति अतः तस्य कोपः भवति दूषणं करोति द्राक्षाफलानि आम्लानि दूषणं करोति आम्लानि अतः अहं न खादामि द्राक्षाफलानि आम्लानि इति उक्त्वा गच्छति अनन्तरम् अग्रे एकोनविंशति पुटम् अथवा 19 पुटे अभ्यासः अस्ति अत्र 3.15 दत्तमस्ति अत्र सपादत्रिवादनम् अनन्तरं पादोन पञ्चवादनम् अनन्तरं पादोन द्वादशवादनम् अनन्तरं सार्ध सप्तवादनम् अनन्तरं सपाद दशवादनम् सार्ध षड्वादनम् सार्ध षड्वादनम् सार्ध षड्वादनम् अनन्तरम् अत्र अद्य श्वः परश्वः अभ्यासः अस्ति अद्य भानुवासरः दत्तमस्ति अद्य भानुवासरः सोमवासरः कदा श्वः सोमवासरः अद्य भानुवासरः भवति चेत् श्वः एव सोमवासरः अतः श्वः सोमवासरः इति लेखनीयं बुधवासरः कदा श्वः सोमवासरः परश्वः मंगलवासरः प्रपरश्वः बुधवासरः अतः प्रपरश्वः बुधवासरः इति लेखनीयम् शनिवासरः कदा पुनः अद्य भानुवासरः अतः ह्यः शनिवासरः सर्वदा अस्माकं बेस् अद्य भवतु अद्य भानुवासरः ह्यः शनिवासरः शुक्रवासरः कदा अद्य भानुवासरः ह्यः शनिवासरः
परह्यः शुक्रवासरः। अनन्तरं मङ्गलवासरे कदा? पुनः अत्र अद्य भानुवासरः, श्वः सोमवासरः, परश्वः मङ्गलवासरः। ईदृशम् एकवारम् उक्त्वा अत्र आगच्छति चेत् स्लिप् न भवति। यावत्पर्यन्तम् अस्माकं किञ्चित् अभ्यासः अपेक्षितः तावत्पर्यन्तं वयं सोपानरीत्या गच्छामः। तदनन्तरं यदा मनसि स्पष्टता भवति इतस्ततः वयं श्वः परश्वः परह्यः ह्यः सर्वं वक्तुं शक्नुमः। आरम्भे अद्य पेग् कृत्वा पुरतः गच्छति श्वः परश्वः प्रपरश्वः, पृष्ठभागे गच्छति ह्यः परह्यः प्रपरह्यः इति एक सोपानरीत्या भवन्तः कुर्वन्तु। अनन्तरम् अत्र किम् अस्ति? अनन्तरं पुटसङ्ख्या 21। अत्र तमिळ् लिप्या संस्कृतं लिखितमस्ति। सुधाकरो नाम चालकः मधुरै नगरे वसति स्म। तस्य 3 पुत्राः आसन्। तस्य गृहं नारायणपुरे आसीत्। तस्य पुत्राः अध्ययने निपुणाः आसन्। सः सुखेन जीवनं कृतवान्। एतद् भवन्तः संस्कृतेन लिखन्तु। अनन्तरम् अत्र पृष्ठभागे उत्तरमपि दत्तमस्ति। आरम्भे तद् न पश्यतु, लिखन्तु, अनन्तरं पश्यन्तु। अनन्तरम् अत्र वाक्यानि सन्ति, तेषां संस्कृतपरिवर्तनं संस्कृतभाषया। अनन्तरं क्रियापदानां विषये आत्मनेपदिरूपं स्वीकरणीयम् इत्यपि दत्तमस्ति। परस्मैपदिरूपं न, आत्मनेपदिरूपम्। अतः मरங்கள் வளர்கின்றன, விருட்சாः வர்தन्ते, अनन्तरं சிறுமிகள் கவலைப்படுகிறார்கள், बालिकाः खिद्यन्ते, शोकम् अनुभवन्ति। बालिकाः अथवा खिद्यन्ते कवलैப்படுகிறார், चिन्ताकुलाः। खिद्यते इति एक धातुः अस्ति, क्रियापदम्। खिद्यते खिद्यते खिद्यन्ते, बालिका खिद्यते, बालिकाः खिद्यन्ते। अनन्तरं நீங்கள் எல்லோரும் காக்கிறீர்கள்। நீங்கள் अत्र बहुवचने अस्ति। यूयं त्रायद्वे, यूयं त्रायद्वे, त्रायते त्रायेते त्रायन्ते, त्रायसे त्रायेथे त्रायद्वे, त्राये त्रायावहे त्रायामहे इति रूपाणि भवन्ति। अनन्तरं तेरुविளக்குகள் प्रकाशिக்கின்றன, मार्गदीपाः प्रकाशन्ते, मार्गदीपाः प्रकाशते प्रकाशन्ते। நாங்கள் யாச்சிக்கிறோம், वयं याचामहे, वयं याचामहे। நீ ஓடுகிறாய், त्वं पलायसे, त्वं दावसि अपि शुद्धमेव, किन्तु अत्र आत्मनेपदी रूपम् उपयुज्य वाक्यं रचयतु इति उक्तमस्ति। अतः पलायनं धावनं समानार्थः। अतः त्वं पलायसे, पलायते पलायेते पलायन्ते, पलायसे पलायेते पलायद्वे, पलाये पलायामहे पलायावहे पलायामहे। अनन्तरं उभयपदी என்றால் என்ன? वयं जानीमः। धातु परस्मैपदी रूपमपि स्वीकरोति, आत्मनेपदी रूपमपि स्वीकरोति चेत् सः धातुः उभयपदी धातुः, तस्य रूपद्वयं स्वीकरोति। पचति, उदाहरणार्थं पचति अपि शुद्धं, पचते अपि शुद्धं, याचति अपि शुद्धं, याचते अपि शुद्धं, करोति अपि शुद्धं, कुरुते अपि शुद्धं। तादृशं केचन धातवः तेषां प्रयोगः आत्मनेपदिवत्तपि भवितुमर्हति, परस्मैपदिवत्तपि भवितुमर्हति। तेषां नाम उभयपदी, उभयपदिनः अथवा उभयपदी धातु। पादोन अर्थः कः? पाद ऊन,
एकपाद ऊनः अतः आङ्ग्लभाषा किल क्वार्टर् टु तदेव पाद ऊन अनन्तरं विनैचொல்லின் मूल विनयादु आदु विनैचொல் इत्युक्ते क्रियापदं क्रियापदस्य मूलं धातुः नामपदस्य मूलं प्रातिपदिकं क्रियापदस्य मूलं धातुः समानरीत्या नामपदस्य अथवा नामपदानां मूलं प्रातिपदिकम् अस्तु अत्र यद् प्रातिपदिकविषये न पृष्टमस्ति अहम् उक्तवान् तावदेव संस्कृतத்தில் எந்த வார்த்தை கால் மணி நேரத்தை குறிக்கும் சபாத सपाद पंचवादनम सपाद षड्वादनम सपाद समाप्तः इति अहं चिन्तयामि इतोपि अत्र तृतीयपाठे अभ्यासः नास्ति इदानीं वयम् अग्रे गच्छामः चतुर्थपाठं प्रति गच्छामः चतुर्थपाठे किम् अस्ति भूतकाल लङ् लङ् रूपाणि अत्र वयं पश्यामः लङ् रूपाणि किं भवति अपठत् अपठताम् अपठन् अपठः अपठतम् अपठत अपठम् अपठाव अपठाम इति परस्मैपदिरूपाणाम् अत्र आत्मनेपदे अवन्दत अवन्देताम् अवन्दन्त अवन्दथाः अवन्देताम् अवन्दत्वम् अवन्दे अवन्दावहि अवन्दामहि इति रूपाणि भवन्ति अस्तु तदपि अत्र दत्तमस्ति पुनः अभ्यासः कुत्र अस्ति